नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्मानुमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रं मरुत तस्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यां दन्नविदुःसुर असुरगणा सेवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ अष्टादशोऽध्यायः। मैत्रेय उवाच इत्थं पृथम् अभिष्टूय रुषा प्रस्फुरितादरं पुनकारावनिर्भीता संस्तभ्यात्मानमात्मना संनियच्चाभिभो मन्युं निबोधश्राविदं च मे सर्वतः सारमादत्ते यदा मधुकरो बुधः अस्मिन् लोके तामुष्मं मुनिर्दिर्भस्तदर्शभिः दृष्टा योगा प्रयुक्ताश्च पुंस्पुंसां श्रेयप्रसिद्धये तानातिष्ठति यः सम्यक् उपायान् पूर्वदर्शितान् अपरश्रद्धयोपेत उपेयान् विन्दतेञ्जसा ताननादृत्य यो विद्वान् अर्थानारभते स्वयं तस्य व्यभिचरन्त्यर्था आरब्धाश्च पुनः पुनः पुरा सृष्टा ह्योषधयो ब्रह्मणा या विशाम्बदे भुज्यमाना मया दृष्टा असद्भिरधृतव्रतैः अपालितान्द्राधृता च भवद्भिर्लोकपालकैः चोरीभूतेतलोकेऽहं यज्ञार्थे ग्रसमौषधीः नूनं तावीरुदक्षिणां मयि कालेन भूयसा तत्र योगेन दृष्टेन भवानादातुमर्हति वत्सं कल्पय मे वीर येनाहं वत्सला तव धोक्षे क्षीरमयान् कामान् अनुरूपं च दोहनं दोग्धारं च महाबाहो भूदाना भूतभावन अन्नमीप्सितमुर्जस्वत् भगवान् वाञ्छते यदि समां च कुरु मां राजन् देवभृष्टं यथापयः अपर्तावपि भद्रं ते उपावर्तेत मे विभो इति प्रियं हितं वाक्यं भुव आदाय भूपतिः वत्सं कृत्वा मनुम्पाणाम् उवोदुत्सीह कलौषधीः तदा परे च सर्वत्र सारमादददे बुधाकां तदोन्ये च यदा कामं दुदुःखु पृथुभावितां ऋषयो दुःखुदुर्देवीम् इन्द्रियेष्वदसत्तमां वत्सं बृहस्पतिं कृत्वा पयच्छन्दोमयं शुचिं
कृत्वा वत्सं सुरगणाम् इन्द्रं सोममधुदुहन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः दैतेया दानवा वत्सं प्रह्लादं असुरर्षभं विदायादूदुहन् क्षीरम् अयपात्रे सुरासवं गन्धर्वाप्सरसो दुक्षन् पात्रे पद्ममये पयः वत्सं विश्वावसुं कृत्वा गान्धर्वं मधुसौभगं वत्सेन पितरो म्यान्वा कव्यं क्षीरमधुक्षदाम् आमपात्रे महाभागाः श्रद्धया श्राद्धदेवताः प्रकल्प्य वत्सं कपिलं सिद्धासङ्कल्पं नामयीं सिद्धिं नभसि विद्यां च ये च विद्याधरादयः अन्ये च मायिनो मायाम् अन्तर्धानाद्भुतात्मनां मयं प्रकल्प्य वत्सं ते दुदुहुर्धारणामयीं यक्षरक्षांसि भूतानि पिशाचा पिशिताशनाः भूदेशवत्सा दुहुः कपालाक्षतजासवं तदा कयो दन्दशूकाः सर्पा नागाश्च तक्षकं विधाय वत्सं दुदुहुर्बिलपात्रे विषं पयः पशवो यवसं क्षीरं वत्सं कृत्वा च गोवृषम् अरण्यपात्रे चाक्षुष मृगेन्द्रेण च दंष्ट्रिणः काव्यादा प्राणिनः क्रव्यं दुदुहु स्वे कळेबरे सुपर्णवत्सा विहगा चरं चाचरमेव च वडवत्सा वनस्तयः पृथग्रसमयं पयः गिरयो किमवद्वत्सा नानादादून् स्वसानुषु सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पयः सर्वकामुत्कदां पृथ्वीं दुदुहु पृथुभाविताम् एवं पृथ्वादय पृथ्वीम् अन्नादस्वन्नमात्मनः दोकवत्सादिभेदेन क्षीरभेदं कुरुद्वः तदो महीपति प्रीतः सर्वकामदुःखां पृथुः दुःखितृत्वे चकारेमं प्रम्नादुःखिर्त्यवत्सलः चूर्णयन् स्वदनुष्क्रोड्यां गिरिकूडानि राजराड् भूमण्डलमिदं मन्यः प्रायश्चक्रे समं विभुः अदास्मिन् भगवान् वैन्यः प्रजानां वृत्तिदपितां निवासान् कल्पया चक्रे तत्र तत्र यदार्हतः ग्रामान् पुरपत्ततानि दुर्गाणि विविधानि च कोशान् व्रजान् सशिबिरान् आकरान् खेडकर्वडान् प्राक्पृतेरुगौनैवैषा पुरग्रामादिकल्पनां यदा सुगं वसन्ति स्म तत्र तत्र कुतो भयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजयेष्टादशोऽध्यायः श्रीकरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते थैंक यू।